हरि ओं विशालाक्षी, कथमस्ति भवती? हे सद्गुणे, भवत्याः आकस्मिकं दर्शनम्। आगच्छ आगच्छ, उपविश। अहम् इतः गच्छन्ती अस्मि, अतः एकवारं भवत्या मिलित्वा गच्छामि इति मत्वा आगतवती। भवत्या कार्ये बाधा न दत्ता खलु? एवं नास्ति, भवत्याः कृते सर्वदा समयः भवति खलु? एवं वा? एकः निमिषः तिष्ठतु। बहिः तापम् अधिकम् अस्ति, भवती श्रान्ता दृश्यते। अहं तक्रम् आनयामि भवत्याः कृते। तक्रं स्वीकुरु। किमेतत् पुस्तकं? बाल्यकाले मध्ये वर्जितं संस्कृतं पुनः प्रारम्भं कृतवती वा? अहं जानामि, भवत्या मनः सर्वदा तत्रैव भ्रमतीति। तथैव खलु, यत्र मनः लग्नः भवति तत् कार्यं करणीयमेव। नो चेत् तस्मिन् विषये मनसि न्यूनता भवति, मनः स्थिरं न भवति। सत्यं विशालाक्षी, संस्कृतव्याकरणस्य अध्ययनं बहु कठिनं भवति, सुलभं नास्ति। तन्निमित्तं गुरोः आवश्यकं किल? एतत् स्वीयपठनेन अवगम्यते किम्? साधारणतया कष्टमेव, परन्तु इदं पुस्तकं रव्वा श्रीहरिमहोदयेन तेलुगु भाषायां विरचितं पाणिनीय अष्टाध्यायी। अस्मिन् पुस्तकं विशेषः कः जानाति? प्रत्येकं सूत्रस्य अनुबन्धे स्थितः अधिकारः, अनुवृत्तिः, काशिकावृत्तिः, वार्तिकानि च सन्ति। एतैः सह सामान्यजनानाम् अवगमनाय तेलुगुभाषायामपि उदाहरणानि दत्तानि। तर्हि क्लिष्टतराणि संस्कृतव्याकरणसूत्राणि इदं पुस्तकं पठित्वा सङ्ग्राह्यते वा? अवश्यं, परन्तु प्राथमिकस्तरे गुरोः साहाय्यम् आवश्यकं। किञ्चित् ज्ञानमादाय एतस्य पुस्तकस्य साहाय्येन स्वयम् अध्ययनं कर्तुं शक्नुमः। तावत्या सुलभशैल्या रचितः अयं ग्रन्थः। पाणिनीयव्याकरणसूत्राणि इति नाम श्रुत्वा एव जनाः भीताः भवन्ति। तादृशं संक्लिष्टं ज्ञानं सरलीकृत्य तेलुगुजनानां कृते प्रदानं सामान्यविषयः नास्ति। एषा विशिष्टा कृतिः खलु? आम्, सत्यं। रव्वा श्रीहरिमहोदयः प्रायः 12 वर्षेभ्यः तपः इति मत्वा अस्माकं कृते पाणिनीय अष्टाध्यायी सूत्राणि तेलुगुभाषायाम् अनूदितवान्। एतस्य ग्रन्थस्य विषयः सर्वे जानीयुः, यतः संस्कृताध्ययनेतॄणां कृते पाणिनीयव्याकरणसूत्राणि एका दिक्सूची इव। सत्यं विशालाक्षी, भवती केवलं ग्रन्थस्य पठनमेव न, तादृशस्य ग्रन्थस्य टिप्पणीमपि दत्तवती। अयं महोदयः पाणिनीय अष्टाध्याय्याः द्विधा विभाजनं कृतवान्। सम्प्रति अहं द्वितीयभागं पठन्ती अस्मि। उत्तमं कार्यं करोति भवती। तव उत्साहं दृष्ट्वा अहमपि पठितुम् इच्छामि। कृपया प्रथमभागं मह्यं ददातु, अहमपि पठामि। अवश्यं ददामि। प्रथमं भवती तक्रं पिब।